येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिसूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो दुर्विजयत्यन्तरा। तत्र इदानीं गतदिवसे वयं चर्चां कृतवन्तः आदिकर्मणि इति विषयेण। आदिकर्मणि तः कर्तरि च इति सूत्रमासीत् अस्माकं चर्चायाः विषयः। तत्र पूर्वम् आदिकर्मविषये अहं प्रतिपादितवान्। आदिकर्मणि निष्ठा वक्तव्या इति वार्तिकविवरणसन्दर्भे अहम् उक्तवान्। कस्यापि क्रियायाः वर्तमानकालिकायाः क्रियायाः आद्यभागः यदा क्रिया आरम्भकालः, क्रियायाः आरम्भकालः तत्र किमुच्यते, आदिकर्म इति उच्यते इति उक्तम्। तद् वयं पठितवन्तः, तस्य विवरणमपि अभवत्। तदनन्तरं तदेव आदिकर्मणि इति विषयः उक्तः। तदनन्तरं पुनः तत्प्रतिपादनानन्तरं तर्हि आदिकर्मणि निष्ठा वक्तव्या इति उक्तम्। अर्थात् तस्य आशयः आदिकर्म यत्र भवति तत्र निष्ठाप्रत्ययः भवति इति उक्तम्। किमर्थं तत्र उक्तम् इत्युक्ते तप्रत्ययः तत्र कस्मिन् अर्थे अस्ति? भूतकालार्थे अस्ति। भूतकालार्थे अस्ति इति कृत्वा तस्य प्रयोगः वर्तमानकाले करणम् इति न भवति। तदर्थं विशेषनियमः कृतः, आदिकर्मणि निष्ठा वक्तव्या। तप्रत्ययः अनन्तरं तवतु प्रत्ययः च भूतार्थवृत्तेः धातोः भवति, वर्तमानार्थवृत्तेः धातोः न भवति। तदर्थं विशेषविधिः। किम्? आदिकर्मणि किं वक्तव्यं? निष्ठा वक्तव्या, निष्ठाप्रत्ययः वक्तव्यः। अर्थात् आदिकर्म यत्र सूच्यते तत्र तु तद् वर्तमानकालः भवति खलु। कार्यारम्भादारभ्य कार्यपरिसमाप्तिपर्यन्तं वर्तमानकालः इत्युच्यते। तदहं पचति इति क्रियापदं स्वीकृत्य तस्य विवरणं कृतवान्। इति सः विषयः तत्र समाप्तः। किम्? आदिकर्मणि निष्ठा वक्तव्या इति विषयः। तदनन्तरं पुनः अग्रिमः विषयः आगतः, आदिकर्मणि तः कर्तरि च इति सूत्रम् अस्ति आचार्यस्य। आदिकर्मणि तः कर्तरि च इति उक्तम्। आदिकर्मार्थे विद्यमाने तत्र धातोः किं भवति? यः क्तप्रत्ययः भवति सः क्तप्रत्ययः कर्तृर्थे च भवति इति उक्तम्। सामान्यतः क्तप्रत्ययः कस्मिन् कयोः अर्थयोः भवति? भावार्थे तथा कर्मार्थे। तयोस्तयोः कृत्यक्तखलर्थाः इति सूत्रमत्र स्मर्तव्यम् अस्माभिः। भावकर्मणोः, तयोः इति भावकर्मणोः कृत्यप्रत्ययः क्तप्रत्ययः खलर्थकाः प्रत्ययाः। एते कस्मिन् अर्थे, कयोः अर्थयोः भवन्ति? भावार्थे तथा कर्मार्थे भवति इति अस्ति। अत्र विशेषविधानं क्रियते। कथम्? आदिकर्मणि, आदिकर्म इत्युक्ते पुनरपि अहं वदामि, आदिकर्म इत्युक्ते वर्तमानकालः। आदिकर्मणः कालः नाम वर्तमानकालः। तर्हि वर्तमानकाले तत्र किं भवति? आदिकर्मणि यः तः प्रत्ययः भवति
सः कर्तरि स्यात् इति उक्तम्। सः कर्तरि स्यात् इति उक्तम्। इति तत्र नियमः कृतः। तत्र चात् भावकर्मणोः इति उक्तम्। चात् भावकर्मणोः, चात् भावकर्मणोः इति किमस्ति? तत्र चकारग्रहणात्, सूत्रे चकारग्रहणमस्ति। चकारग्रहणात् तत्र किं करणीयं? तत्र भावार्थे कर्मार्थे च भवति इति उक्तम्। अर्थात् किं किम् अस्ति? आदिकर्मणि तप्रत्ययः कर्तृत्वे भवति, कर्मणि भवति, भावे च भवति, त्रिषु अर्थेषु च भवति इति उक्तम्। पुनरपि वदामि, आदिकर्मणः विवरणं करिष्यामि। आदि च आदः कर्म, आदिकर्म इत्युच्यते। तत्र एवमस्ति, तस्य आशयः एका क्रिया, तस्य आरम्भतः अन्तपर्यन्तं स क्रिया भवति वर्तमानकालः, तस्य आरम्भः भागः यः भवति क्रियायाः, तस्य आदिकर्म इत्युच्यते। आदिकर्म इत्युच्यते। यदा उदाहरणाय पचति इति क्रियापदं स्वीकुर्मः, पाकक्रियायाः भिन्न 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 भागाः भवन्ति। तत्र तण्डुलप्रक्षालनात् आरभ्य पाकपर्यन्तं, समाप्तिपर्यन्तं याः क्रियाः भवन्ति ताः सर्वाः वस्तुतः पचति इत्यस्य अन्तर्भूतक्रियाः भवन्ति। तर्हि एकस्य धातोः नानार्थः भवति वा इति विषयः अस्ति चर्चायां। तद् वयम् अग्रे भूषणसारादिषु ग्रन्थेषु तस्मिन् विषये चर्चाः सन्ति। तस्मिन् सन्दर्भे तस्मिन् विषये पठामः। किञ्चित् विषये तु अहम् इदानीं यदा मम प्रतिशनिवासरस्य कारकवर्गः भवति तत्र किञ्चित् एतस्मिन् विषये प्रतिपादयिष्यामि। अग्रिमसप्ताहात् यदा आरभते तत्र अहं धातुविषये इतोपि अधिकं विवरणं करिष्यामि। तत्र आदिकर्मणि तः कर्तरि च इति सामान्यं सूत्रं। तर्हि आशयः स्पष्टः। यदा वर्तमानकालक्रिया तस्य आद्यभागः यः भवति तत्र तप्रत्ययः भवति, कर्तरि स्यात्, चकारग्रहणात् भावकर्मणोः इत्यपि उक्तम्। एतावदुक्त्वा वयम् अग्रे गच्छामः। एतावत्पर्यन्तम् अस्माकं ह्यस्तनविषयः आसीत्। इदानीम् अग्रिमविषयः एतत् सूत्रं विभाषा भावादिकर्मणोः इति। विभाषा भावादिकर्मणोः, भावादिकर्मणोः इति उक्तम्। भावादिकर्मणोः इत्युक्ते तत्र समासः। तत्र आदिकर्म इति भवन्तः जानन्ति, इतः पूर्वम् उक्तम्। आदिकर्म इति आदि च अधः कर्म, तत्र आदिकर्म इत्युच्यते। भावश्च आदिकर्म च भावादिकर्मणौ इति। भावश्च कर्मणि इति भवति खलु। भावश्च आदिकर्म च, भावश्च आदिकर्म च भावादिकर्मणि इति भवति। कर्म कर्मणि कर्मणि भावकर्मणि। तदनन्तरं पुनः तयोः भावादिकर्मणोः इति, तत्र भावादिकर्मणोः इति तत्र विवरणं भवति। कर्मधारयः, कर्मधारय गर्भ इतरेतरयोगद्वन्द्वः इत्युच्यते। कर्मधारयद् एकक्षणं वयं सूत्रम् अत्र पश्यामः। सूत्रसङ्ख्या का अस्ति? विभाषा भावादिकर्मणोः इति। तर्हि विभाषा इति प्रथमा एकवचनं, भावादिकर्मणोः इति सप्तमी द्विवचनम्। आदितः इति अनुवर्तते, न इट् इति अनुवर्तते अर्धधातुकस्य इड्वलादेः। निष्ठायाम्, एते सर्वे एतस्य अनुवृत्तयः। आदितश्च न नेडुवशिकृति इति अस्ति। नेडुवशिकृति इति सूत्रात् नेट् इति अनुवर्तते। तदनन्तरं पुनः निष्ठायां, श्वीतितो निष्ठायाम् इति सूत्रात्। वारं वारम् अहं सूत्राणाम् उच्चारणं, तेन श्रवणसंस्कारः भवति, सूत्रस्मरणं भवति भविष्यकाले। तदर्थं वस्तुतः भवन्तः अपि जानन्ति कदाचित् अधिकारः इति तत्र अङ्गस्य इत्यधिकारः सप्तमाध्यायस्य द्वितीयपादस्य सूत्रमिदं। तत्र एवमस्ति,
एवं विषयः अस्ति तत्र भावे आदिकर्मणि च आदितः धातोः विभाषा निष्ठायाम् इडागमः न भवति इति अस्ति। भावार्थे तथा आदिकर्म इत्यत्र इत्यर्थे च भावार्थे आदिकर्मार्थे च आदित् धातोः विहित निष्ठा प्रत्ययस्य विकल्पेन इटागमः न भवति इति। अर्थात् तत्र विकल्पेन इट् न भवति इति तस्य आशयः। तत्र किमस्ति, यद्यपि विकल्पेन इट् भवति तथा तत्रापि तत्र विकल्पेन इटागमः न भवति इति वस्तुतः अर्थः भवति। अर्थात् विकल्पेन इट् भवति इति एकः आशयः, विकल्पेन इट्टागमः न भवति इति। तत्र पश्यामः वयं किञ्चित् विशिष्ट अर्थः अस्ति। भावे च आदिकर्मणि च आदितो निष्ठायाः इट् वा स्यात् इति सिद्धान्तकौमुदी। अत्र पश्यतु, एतत् किञ्चित् भिन्नार्थः अत्र दत्तः दृश्यते। भावे आदिकर्मणि निष्ठाया इट् वा स्यात् इति अस्ति। तस्य आशयः कः? भावे आदिकर्मणि च आदित् धातु स्पष्टमस्ति, आकार इत् भवति तादृश धातु, तस्मात् धातोः आदितः धातोः निष्ठायाः इट् वा स्यात् इति उक्तम्। आदित् धातोः तत्र विवरणे किञ्चित् विकल्पेन इट्टागमः भवति इति उक्तम्। तत्र आदितश्च इत्यपि अस्ति। तत्र एकक्षणं तत्र विकल्पेन इट्टागमः भवति इत्येव आशयः। तेन किं भवति विकल्पेन इट्टागमः भवति इति कृत्वा तत्र रूपद्वयं भवति। एकं तु इडागमसहितं रूपं भवति, अपरं तु इडागमरहितं रूपं भवति इति दृश्यते तथा। उदाहरणाद्वयं सूत्रार्थः सिद्धान्तकौमुद्याः सूत्रार्थे तु क्लेशः नास्ति, तत् स्पष्टमस्ति। भावे आदिकर्मणि च आदितः निष्ठायाः इट् वा स्यात् विकल्पेन भवति इति उक्तं। तत्र वैकल्पिकं रूपम् उक्तं। तत्र आकारान्त तत्र आदित् धातोः इति आकारः। आदित् धातु इत्युक्ते यः धातुः आकारः, यस्मिन् धातु आकारः इत् भवति सः धातुः आदित् भवति। आदित् धातोः इति उक्तं। तत्र स्पष्टमस्ति। तत्र एतस्मिन् किं भावे च आदिकर्मणि च आदितः धातोः विभाषा निष्ठायाम् इडागमः न भवति इति तत्र दृश्यते। तत्र मम स्पष्टता नास्ति तत्र विवरणे। तद् विकल्पेन इडागमः भवति इति अस्ति। अस्तु, नाम कुत्रचित् मम अत्र काशिकायां तत्र मम स्पष्टता न भासते। एनिवे अनन्तरं पश्यामि। अहम् इदानीम् एतं पक्षं स्वीकृत्य गच्छामि। भावे आदिकर्मणि च आदितः निष्ठायाः इट् वा इति पक्षं स्वीकृत्य गच्छामि। विभाषा भावादिकर्मणोः आदितो निष्ठाया इट् वा इति आदितस्य इत्यतः आदित इति, श्वीतितः इत्यतः निष्ठाग्रहणं, नेड्वशि इत्यतः नेति च अनुवर्तते। न इति अनुवृत्तिः अस्ति। निषेधस्य वैकल्पिकत्वात् पक्षे इट् अभ्यनुज्ञायते। रैट्। अत्र किञ्चित् विशेषः अस्ति। विशेषः कः इत्युक्ते अत्र नकारस्य विकल्पार्थः स्वीकृतः अस्ति। नञः वैकल्पिकार्थः। तद् भवन्तः स्मरन्ति वा कोऽपि? नञः अर्थाः सिमरन् भवती स्मरति श्लोकं? नञर्थाः विभाषा इति न भवति तत्र अस्ति। वैकल्पिकत्वात् पक्षे इडित्य अभ्यनुज्ञायते अस्ति। परमलघुमञ्जुषायां तथा विवरणमस्ति। अहम् अनन्तरं पश्यामि। इदानीं निषेधस्य वैकल्पिकत्वात् पक्षे इड अभ्यनुज्ञायते इति अस्ति। एतद् वाक्यं तस्य प्रमाणं। तदेव मम कुत्रचित् संशयः। पश्यतु, निषेधः न इति अनुवर्तते। न इति अनुवृत्य तत्र न इति निषेधस्य वैकल्पिकत्वात् पक्षे इड इति अभ्यनुज्ञायते इति बालमनोरमा।
बालमनोरमायाः अर्थः अर्थात् नकारस्य अत्र न इत्यस्य निषेधः अर्थः नास्ति, निषेधस्य वैकल्पिकत्वात् इति। निषेधस्य वैकल्पिकत्वम् अस्ति अत्र। निषेधः विकल्पेन भवति, तर्हि तत्र विकल्पेन रूपं भवति इति आशयः। तत्र निषेधस्य वैकल्पिकत्वात् न इति अनुवर्तते, निषेधस्य वैकल्पिकत्वात् पक्षे इटिति। एवमपि भवति खलु, यदि निषेधस्य वैकल्पिकत्वं भवति चेत् निषेधपक्षः अपि भवति, अनन्तरं सद्भावपक्षः अपि भवति, अर्थात् इट् भवति इति, इत्युक्ते वैकल्पिकः भवति। अस्तु, नाम वैकल्पिकः इट् अस्ति। उदाहरणं पश्यामः, उदाहरणात् स्पष्टता भवति। भवत्याः ध्वनिः न श्रूयते, त्यजतु, चिन्ता नास्ति। तत्र उदाहरणं पश्यामः। उदाहरणम् एवमस्ति, प्रस्वेदितः चैत्रः इति उदाहरणमस्ति। प्रस्वेदितः चैत्रः, पश्यतु। तत्र किमर्थम् इत्युक्ते प्रस्वेदितः चैत्रः इत्यत्र तत्र आदिकर्मणि इति तत्र अस्ति। प्रस्वेदितं तेन इति भावार्थे अस्ति। उदाहरणद्वयमस्ति, विभाषा अस्ति, तत्र भावादिकर्मणोः इति अस्ति। तर्हि भावार्थे अनन्तरम् आदिकर्मणि इति उभयमस्ति। तेन कारणेन तत्र उदाहरणमपि द्वयमस्ति। प्रस्वेदितः चैत्रः इति अस्ति। प्रस्वेदितः चैत्रः इत्यत्र धातुः अस्ति, श्विदा इति धातुः अस्ति। प्रपूर्वक श्विदा इति धातुः। षकारस्य सकारादेशः भवति चेत् स्विदा इति भवति। निश्विदा धातुं पश्यामः। एकक्षणं, तत्र श्वि इति करणीयं भवति। स्वित् पश्यतु, स्वित् धातु न एतत् नास्ति, क्षम्यताम्, एतत् धातु नास्ति। निश्विता इति धातु अस्ति। निश्विता इति मुद्रणं करणीयं भवति। किमर्थं न आयाति? निश्विता इति अस्ति। अच्छा, सर्वधातवः अत्र किमस्ति? निश्विता स्नेहमोचनयोः इति धातु। यस्, किञ्चित् तस्य तद् धातु किञ्चित् एवमस्ति। तस्य पश्यतु, मूलधातुं पश्यतु भवन्तः। निश्विता स्नेहनमोचनयोः इति भवति धातु। निश्विता स्नेहनमोचनयोः इति धातु अस्ति। निश्विता स्नेहनमोचनयोः इति धातु अस्ति। तत्र एवमस्ति, षकारस्य सकारः ञि इत्यस्य लोपः। आदिर्ञिटुडवः इति सूत्रम्। आदिर्ञिटुडवः इति सूत्रेण ञकारस्य संज्ञालोपः भवति। तदनन्तरं पुनः श्विदा इति भवति। आकारः इत् अस्ति। आकारः इत् अस्ति इति कृत्वा तत्र किं भवति? तस्य लोपः भवति। तेन एतत् आदित् धातुः अस्ति। मूलतः आदित् धातुः अस्ति। आदित्य धातु भवति। एवं पश्यतु, एवमस्ति खलु, मूलधातु एवमस्ति। आदिर्निडुडवः इति ञि इत्यस्य लोपः भवति। आकारः अनन्तरं तत्र अनुस्वारः, तस्यापि लोपः भवति। तर्हि किं भवति? श्विद् इति भवति।
पुनः सकारस्य पुनः किं भवति सकारस्य षकारस्य सकारे स्विद इति भवति एवं स्विद धातु भवति राइट आदित् धातु अस्ति प्र इति उपसर्गः तर्हि प्र उपसर्गपूर्वक स्विद धातु प्र उपसर्गपूर्वक स्विद धातु तस्माद् आदिकर्मणि निष्ठा वक्तव्या इति वार्तिकेन आदिकर्मार्थे यदा यदा तत्र एतस्य आशयः एवम् अस्ति प्रस्वेदनक्रियाम् आरब्धवान् प्रस्वेदनक्रिया आरब्धः इति यदा किञ्चित् स्वेदनम् इत्यादिकं चैत्रकर्तृक आरभ्यमाण प्रस्वेदनक्रिया इत्यर्थः चैत्रकर्तृक आरभ्यमाण प्रस्वेदनक्रिया इति अर्थः भवति आदिकर्म अस्ति प्रस्वेदनक्रियायाः आरम्भः तर्हि प्रस्विद अस्मिन् अर्थे पूर्वतनवार्तिकं स्मरन्तु आदिकर्मणि निष्ठा वक्तव्या इति वार्तिकेन अत्र तप्रत्ययः भवति प्रस्विदत तर्हि किं भवति प्रस्विदत इति स्थिते तत्र पुनः प्रस्विदत इति स्थिते विभाषा भावादिकर्मणोः इति सूत्रेण तत्र विकल्पेन इट्टागमः भवति चेत् प्रस्विद इति भवति प्रस्विद अनन्तरं इ अनन्तरं त इति भवति तर्हि प्रस्विद इत इति भवति तत्र अकित्वद्भावः भवति एतस्य अकित्वद्भावः भवति तद् वयं पूर्वं स्विद धातु पूर्वम् आगतं भवन्तः स्मरन्ति एतत् सूत्रं स्मरतु एतद् वस्तुतः सूत्रं किञ्चित् पूर्वम् आरब्धमस्ति अस्माभिः पश्यतु एतेन शीङ् स्विदि मिति क्ष्विति धृषः इति सूत्रेण अत्र स्विद धातु अस्ति स्विद धातोः तत्र किं भवति अकित्वद्भावः वयं तत् ह्यः दृष्टवन्तः अकित्वद्भावः भवति चेत् कित् नास्ति एतत् कित् नास्ति इति गणनीयम् एषः विषयः वयं ह्यः चर्चितवन्तः एतं विषये तर्हि कित्वत् नास्ति इति कृत्वा तत्र किं भवति इदानीं प्रास्विद इत इत्यत्र किं भवति अनेन सूत्रेण निष्ठा शीङ् स्विदि मिति क्ष्विति धृषः इति सूत्रेण किं भवति अकित्वद्भावः तद् सर्वदा नोट् कृत्वा स्थापनीयम् अकित्वद्भावः भवति अकित्वद्भावः इत्युच्यते अर्थात् कित् नास्ति क्ता अस्ति अत्र क्ता अस्ति चेदपि तस्य विशेषरूपेण अतिदेशः क्रियते अकित्वद्भावः इति तेन किं भवति अत्र अनेन लाभः कः इत्युक्ते स्विद धातोः पुगन्तलघुपथस्य इति सूत्रेण तत्र गुणः भवति पुगन्तलघुपथस्य इति सूत्रेण गुणः भवति तेन किं भवति स्विद धातोः गुणः भवति चेत् स्वे अनन्तरं द प्रस्वेद इत इति भवति प्रस्वेद इत इति रूपं भवति पुगन्तलघुपथस्य इति गुणे प्राप्ते तत्र किं भवति प्रस्वेदित इति रूपं भवति प्रस्वेदित इति रूपं भवति तस्मात् सुप्रत्यये रुत्वे विसर्गे प्रस्वेदितः इति भवति इदानीम् इट् वैकल्पिकमस्ति तर्हि तत्र किं भवति इदानीम् इट्टागमः न भवति चेत् कथं भवति तदपि पश्यामः स्विद अनन्तरं ता इति भवति इडागमः न भवति चेत् पूर्वोक्तसूत्रेण अकित्वद्भावः अपि न भवति तप्रत्यये तत्र इट् पक्षे तत्र अकित्वद्भावः भवति इट् नास्ति चेत् अकित्वद्भावः न भवति तत्र इट् युक्तादेव सेट् अकित्वद्भावः सेटि अकित्वद्भावः
यदि सेट् नास्ति, इट् नास्ति, इट् नास्ति चेत् अकित्वद्भावः नास्ति। तत्र तु कित्वम् अस्ति, तर्हि लघुपदगुणः अत्र न भवति। कित् अस्ति चेत् गुणः न भवति, कित् नास्ति चेत् गुणः भवति। भवन्तः जानन्ति किङ् इति च इति सूत्रं तत्र निषेधः भवति। रदाभ्यां निष्ठातोः इति सूत्रेण तकारस्य नकारादेशः भवति। प्रस्विद् प्रस्वित् इति भवति। तदनन्तरं तकारस्य स्थाने किं भवति, तकारस्य स्थाने नकारः भवति। रदाभ्यां निष्ठातो इति सूत्रेण, रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रेण तत्र किं भवति, प्रस्वित् न इति। केवलं तथा नास्ति, दकारस्य स्थानेपि नकारः भवति, नकारादेशः भवति अनेन सूत्रेण। प्रस्वि अनन्तरं दकारस्य स्थाने नकारे प्रस्विन्, तदनन्तरं पुनः नकारः प्रस्विन्न इति भवति। प्रस्विन्नः इति सुप्रत्ययरुते विसर्गे प्रस्विन्नः इति रूपं भवति। तर्हि प्रस्वेदितः इत्यपि रूपमस्ति, प्रस्विन्नः इत्यपि रूपमस्ति। यदा इडागमपक्षे प्रस्वेदितः इति रूपम्, इडागम अभावपक्षे प्रस्विन्नः इति रूपं भवति। एवं रूपद्वयं तत्र निष्पद्यते। तावदेव तत्र वक्तव्यमस्ति। प्रस्वेदितः चैत्रः, तत्र पुनः प्रस्वेदितं तेन इति भावार्थे। तद्वयं तत्र विशेषतया वक्तव्यं नास्ति, एतदेव समानं। तत्र सुप्रत्ययामादेशे पूर्वरूपे प्रस्वेदितम् इति भवति। अत्र एवमस्ति, एकविषयः अत्र आचार्यः एकं विषयं सूचयति। निष्विता इति भ्वादिरत्र गृह्यते नीद्भिः साहचर्यात् इति। तत्र किमस्ति, आचार्यः तत्र निष्विता इति तत्र अयं धातुः भ्वादिगणेपि अस्ति, दिवादिगणेपि अस्ति। दिवादिगणे श्विता गात्ररक्षणे इति अस्ति। श्विता गात्ररक्षणे इति धातुः अस्ति, तस्य ग्रहणम् अत्र नास्ति इति वदति। किमर्थं, तद् कथं ज्ञायते इत्युक्ते तत्र ञि साहचर्यात् इति उक्तं। ञि साहचर्यात्, तत्र ञि साहचर्यात् तत्र सर्वेषामपि धातूनां तत्र ञि साहचर्य धातवः तत्र भवन्ति। तेन कारणेन तत्र अन्य धातवः अपि तादृशाः एव, सर्वेषां धातूनां ञि इति साहचर्यमस्ति। ञिमदा, तत्र सर्वे धातवः एवं सन्ति। ञिष्वता, तदनन्तरं पुनः ञिदृशा। तस्मिन् सूत्रे ये धातवः भवन्ति, किं किं शीङ् त्यक्त्वा अन्यत् स्विद्, स्विदि मूलधातुः किमस्ति, मूलधातु इदानीं मया उक्तम्, इदानीं वयं पठितवन्तः ञिष्विता। अनन्तरं पुनः किमस्ति, मिति धातु। मिति इति कः धातुः अस्ति, मूलधातुः ञिमिदा। तृतीयः कः अस्ति, क्ष्विद्, तस्य मूलधातुः किमस्ति, ञिक्ष्विदा। अन्तिममस्ति दृश्, दृश् धातोः मूलधातुः किमस्ति, ञिदृशा। तर्हि सर्वेषामपि तत्र ञि इति साहचर्यमस्ति। तेन कारणेन क्ष्विदा इत्यस्यापि ञि युक्त श्विद ग्रहणं भवति। सामान्य श्विदा इति धातोः ग्रहणम् अत्र न करणीयम् इति। तस्य कृते परिभाषां वयं जानीमः। तस्य का परिभाषा अस्ति, अहं ह्यः उक्तवान्। सहचरित असहचरितयोः, सहचरित असहचरितयोः किं भवति, सहचरितस्यैव ग्रहणम् इति परिभाषा। सहचरित सहचरित असहचरितयोः सहचरितस्यैव ग्रहणं भवति। तेन किं भवति इति वयं पश्यामः। अत्र पश्यतु, श्विता गात्ररक्षणे इत्यपि धातुः अस्ति। पश्यतु,
अत्र ञि नास्ति, भेदः एषः एव। अत्र पश्यतु, श्विदा इति अस्ति केवलं। श्विदा गात्ररक्षणे, गात्रप्रक्षरणे, रक्षणं न गात्रप्रक्षरणे इति अस्ति। सिद्ध्यति सिद्ध्यतः सिद्ध्यन्ति इति रूपम्। अनन्तरम् एतदपि समानमेव अस्ति, पश्यतु अत्र। एतद्वयमपि इदानीं वयं द्रष्टुं शक्नुमः। पश्यतु अत्र स्नेहमोचनयोः इति तत्र निश्विता। तर्हि पूर्वोक्तविषयः स्वित इति तत्र किं भवति, तत्र एतद् भुवादिगणे अस्ति। अनन्तरं पूर्वं यद् अस्माभिः दृष्टं तत्तु दिवादिगणे अस्ति। एषा श्विता इति केवलश्विता इति दिवादिगणे अस्ति, निश्विता इति भुवादिगणे अस्ति। तर्हि अत्र कः धातुः स्वीकर्तव्यः? भुवादिगणपठितधातुः स्वीकर्तव्यः इति नियमः। भुवादिगणपठित एतत् स्विद् दिवादि, निश्विद भुवादि। तर्हि एतस्य ग्रहणं कर्तव्यं। तस्य लाजिक् किमस्ति? तत्र तस्मिन् सूत्रे ये धातवः प्रतिपादिताः तत्र सर्वेऽपि धातवः ञि इति अनुबन्धसहिताः। तेन कारणेन अत्रापि ञि अनुबन्धक धातोः ग्रहणं करणीयम् इति। तत्र सर्वधातुभ्यः ञि अस्ति। अस्तु नाम, तर्हि तद् अभवत्। इदानीं निश्विता अभवत् खलु। तत्र पश्यतु, निश्विता भुवादिरत्र गृह्यते ञिद्भिः साहचर्यात् इति उक्तम्। ञिद्भिः साहचर्यात्। स्विद्यतेस्तु स्विदितः इत्येव। तत्र एवं किमपि नास्ति। सिद्ध्यते इति द्वितीयधातुं वयं स्वीकुर्मः। एतत् न, पूर्वतनधातुं वयं स्वीकुर्मः, स्विदधातुं स्वीकुर्मः। तर्हि एतत् किमपि न भवति, साक्षात् स्विदितः इति रूपं भवति। कथं? स्विद् भवति, अनन्तरं ता भवति, अनन्तरं पुनः ता भवति, ततः पूर्वम् इडागमः भवति, एवं स्विदितः इति रूपं भवति। तस्य स्विदितः इति रूपं भवति इति तदेव आचार्यः उक्तवान्। स्विदधातोः तु स्विदितः इति रूपं भवति। स्विदितः। इति धातुद्वयोः धातोः परिचयः जातः। इदानीं वयम् अग्रे गच्छामः। निमिदा, निक्षिदा, दिवादि भुवादि च। तत्र एवमस्ति धातुद्वयं। किमस्ति तत्र? निमिदा, निक्षिदा इति दिवादि भुवादि च। तत्र उभयोरपि ग्रहणं भवति। अत्र निमिदा इति धातु, निक्षिदा इति धातु उभयत्रापि अस्ति। दिवादिगणे अपि अस्ति, भुवादिगणे अपि अस्ति। द्वयोरपि ग्रहणम् अत्र क्रियते इति आशयः। किं धातु अस्ति? निमिदा इति धातु। पश्यामः वयम्। मिद धातु अस्ति खलु। निमिदा इति पश्यामः। पश्यतु, अत्र निमिदा इति धातु अस्ति। भुवादिगणस्य धातु दृष्टा। अत्र मेदते, मेदते, मेदेदे, मेदन्ते इति। टू बी ग्रीसी, टू बी सॉफ्ट, टू मेल्ट, टू लव इत्यादिषु अर्थेषु किम् अस्ति? मेदते इति प्रयोगः भवति। तत्र मेदते इति निमिदा स्नेहने इति भुवादि। एकक्षणं पश्यामः वयम्। इतोपि तस्य मेदते अभवत् मी, अनन्तरं निमिदा स्नेहने इति दिवादि मध्ये अपि अस्ति। पश्यतु, दिवादिगणे अपि धातुः अस्ति। तत्र मेद्यति, मेद्यतः, मेद्यन्ति इति भवति। एकत्र मेदति आसीत्, अत्र किमस्ति?
मेद्यति इति प्रयोगः दिवादिभ्यः शन् शन् विकरण प्रत्ययः तेन कारणेन मेद्यति इति प्रयोगः भवति भुवादि मध्ये शप् अस्ति तेन कारणेन मेदति इति रूपं भवति इति रूपद्वयं तर्हि उभयोरपि धातोः गणना अत्र कृता अस्ति ग्रहणं कर्तव्यम् अत्र अस्मिन् सूत्रे इति निमिता निक्षिता निमिता निक्षिता इति दिवादि भुवादि च प्रमेदितः प्रमेदितवान् प्रक्ष्वेदितः प्रक्ष्वेदितवान् प्रदर्शितः प्रदर्शितवान् इति सेट् किम् इति पृष्टं प्रस्विन्नः प्रस्विन्नं तेन एतद् अस्माभिः दृष्टम् एतद् पुनः वक्तव्यं नास्ति एतद् दलप्रयोजनम् अस्माभिः पूर्वमेव दृष्टं तर्हि निमिता इति भवति निमिता इत्यत्र कथं भवति प्रा उपसर्गपूर्वकः अस्ति प्रा उपसर्गपूर्वक मिद मिद धातु प्रा उपसर्गः अनन्तरं मिद धातु इति प्रमिद इति भवति प्रमिद इति आदिकर्मणि निष्ठा वक्तव्या इति सूत्रे वार्तिकेन तत्र तप्रत्ययः भवति तदनन्तरं पुनः तत्र विकल्पेन इडागमः भवति विभाषा धात्वादिकर्म भावादिकर्मणोः इति सूत्रेण विकल्पेन इडागमः भवति तर्हि प्रमीद प्रमीद इति भवति तदनन्तरम् ईत इति भवति प्रमीदित इति रूपं भवति प्रमीदित प्रमीदित इति भवति प्रमीदित इति स्थिते तत्र अकित्वद्भावः भवति किद्वत्वं नास्ति तेन कारणेन पुगन्धलघुपथस्य इति गुणः प्रा इति भवति प्रा मे दि ता इति भवति प्रमेदितः इति रूपं भवति प्रमिद इता भवति पुगन्धलघुपथस्य इति गुणः भवति गुणे सति प्रमेद इता प्रमेदित इति सुप्रत्यय ऋत्वे विसर्गे प्रमेदितः इति रूपं भवति तदनन्तरं पुनः प्रमेदितः इति भवति यदि इडागम अभावः भवति इडागमः नास्ति चेत् प्रमिन्न इति रूपं भवति प्रमिन्नः इति भवति कारणं तत्र कथं भवति प्रमिन्नः इति प्रमिदत रदाभ्यां निष्ठातो इति सूत्रेण तत्र नकारः तर्हि प्रमिन न प्रमिन्न इति रूपं भवति यदा पूर्वं वयं प्रस्विन्नः इति कृतवन्तः तद्वत् अत्र प्रमिन्नः इति रूपं भवति अग्रिमधातु अस्ति क्ष्विद क्ष्विदा इति धातु पश्यतु निक्ष्विदा एतस्यापि एषः धातुः अपि वस्तुतः उभयत्रापि अस्ति भुवादिगणे अपि अस्ति दिवादिगणे अपि अस्ति पश्यतु क्ष्विद निक्ष्विदा स्नेहमोचनयोः इति भुवादि आत्मनेपदी क्ष्विद धातु तत्र दिवादिगणे अस्ति चेत् परस्मैपदी इति अस्ति रूपाणि पश्यामः एकवारं पश्यतु निक्ष्विदा स्नेहमोचनयोः क्ष्वेदते क्ष्वेदते क्ष्वेदेते क्ष्वेदन्ते इति भवति क्ष्वेदते क्ष्वेदेते क्ष्वेदन्ते इति तत्र रूपं भवति वस्तुतः अयं धातुः आत्मनेपदी अस्ति परन्तु द्व्योभ्यो लुङि अनेन सूत्रेण लुङ्लकारस्य विषयस्य परस्मैपदस्य रूपाणि अपि जायन्ते किञ्चित् विशेषः अस्ति अस्य विशेषः नाम आत्मनेपदी धातु परन्तु लुङ् लकारे परस्मैपदस्य रूपाणि अपि भवन्ति इति अस्ति निक्ष्विता अव्यक्ते शब्दे अपि अन्यः कश्चन धातुः इत्यत्र पाठितः अस्ति तस्य केवलं परस्मैपदस्यैव रूपाणि जायन्ते तथा च द्युतादि नाम्नि गणे अपि न अन्तर्भवन्ति
अस्तु इति एतद्रूपमस्ति। तस्य पुनः प्रक्रिया नाम किं भवति? प्रक्रियायां किं भवति? प्रक्ष्वेदितः, प्रक्ष्वेदितवान् इति। इदानीम् अहम् अधिकं न करोमि। प्र अनन्तरं क्ष्विद्, क्ष्विद् धातु इडागमः विकल्पेन तप्रत्ययः एवमेव अस्ति। पुगन्तलघुपथस्य अकिद्वद्भावः, अकिद्वद्भावः भवति चेत् पुगन्तलघुपथस्य इति सूत्रेण गुणः प्र अनन्तरं किं भवति? क्ष्वी, क्ष्वे भवति, क्ष्वे भवति खलु। एकक्षणं क्ष्वे अभवत्। तदनन्तरं किं भवति? क्ष्वेदित इति भवति। क्ष्वेद इ-त, क्ष्वेदित, प्रक्ष्वेदित, सुप्रत्ययरुक्ते विसर्गे, सुप्रत्ययरुक्ते विसर्गे प्रक्ष्वेदितः। तव तु प्रत्ययः भवति चेत् प्रक्ष्वेदितवान् इति भवति। पूर्वोक्त सर्व उदाहरणेषु एवमेव। तव तु प्रत्ययः भवति चेत् प्रमेदितवान्, प्रस्वेदितवान् इति रूपं भवति। यदि इडागमः न भवति चेत् कीदृशं रूपं भवति? प्रक्ष्विण्णः इति भवति। प्रक्ष्विद् इति भवति खलु। प्रक्ष्वित, प्रक्षित त इति भवति। तकारस्य स्थाने नकारः भवति ददाभ्यां निष्ठातो इति सूत्रेण। दकारस्य स्थाने नकारः भवति। प्रक्ष्विन्न, नकारस्य णत्वं पुनः नकारस्य णत्वं, तर्हि किं भवति? प्रक्ष्विण्णः इति भवति। प्रक्ष्वी नकारस्य णत्वं भवति, पुनः तेन कारणेन अपरस्य नकारस्य अपि णत्वं भवति। तर्हि किं भवति? नकारः भवति न अनन्तरं पुनः न, तदनन्तरं सुप्रत्ययरुक्ते विसर्गे प्रक्ष्विण्णः इति रूपं भवति। प्रक्ष्विण्णः इति एतस्य रूपं भवति। अर्थात् इडागम अभावपक्षे प्रक्ष्विण्णः प्रक्ष्विण्णवान् इति रूपं भवति। प्रक्ष्विण्णः प्रक्ष्विण्णवान् इति भवति तत्र। इतोपि एकम् उदाहरणं। एतत् सर्वं वस्तुतः धातवः निष्ठा, शीङ्, स्विति, मिति, क्ष्विति, दृशः इत्यस्य उदाहरणानि चलति। अर्थात् सूत्रसंख्या 3052। तर्हि अन्तिमम् उदाहरणमस्ति दृश, दृशधातु। दृशधातु अस्ति। दृशधातु वयं पश्यामः। अत्र पश्यतु, एतत् सूत्रं चलति खलु। तत्र दृशधातु इति अभवत्। इदानीं स्विति अभवत्, मिति अभवत्, क्ष्विति अभवत्, दृश इति अभवत्। इदानीं दृशधातोः उदाहरणमस्ति प्रदर्शितः, प्रदर्शितवान् इति अस्ति। तर्हि तत्र ञि दृशा इति धातु। निदृशा इति धातु अस्ति। निदृशा प्रागल्भ्ये स्वादिगणे अस्ति। पश्यतु, धृष्णोति इति क्रियापदम्। धृष्णोति इति क्रियापदमस्ति। धृष्णोति, धृष्णुतः, धृष्णुवन्ति, धृष्णोषि, धृष्णुतः, धृष्णुथ, धृष्णोमि, धृष्णुवः, धृष्णुमः इति सिद्धरूपं भवति। टू बोस्ट, टू प्राउड, टू शो ऑफ इत्यादिषु अर्थेषु निदृशा प्रागल्भ्ये इति धातु। तत्र
पश्यामः। प्र उपसर्गपूर्वक अर्थात दर्शनं कर्तुम् आरब्धवान् इत्यर्थे भवति प्रयोगः। आदित् अस्ति, सर्वाः धातवः आदित् अस्ति, तत्सर्वम् इदानीं विशेषतया वक्तव्यं नास्ति। आदित् धातवः तत्र धृष् धृषधातु इति अस्ति, धृषधातु अस्ति। अत्र धृषधातोः प्रा उपसर्गः, तर्हि पूर्वोक्तप्रकारेण सर्वं भवति। प्रा उपसर्गः धृषधातु, तस्मात् इडागमः तप्रत्ययः। तर्हि किं भवति अत्र? प्रा उपसर्गः पुगन्तलघुपदस्य इति गुणः, पुगन्तलघुपदस्य इति सूत्रेण गुणे तत्र किं भवति? तत्र धर् इति भवति, ऋकारस्य गुणे धर् भवति। धर् अनन्तरं प्रधर्ष इति भवति, पश्य गुणे अनन्तरं ततः ईता इति भवति, मिलित्वा प्रदर्शितः इति भवति। प्रदर्शित इति भवति, सुप्रत्ययरुक्ते विसर्गे प्रदर्शितः इति भवति। प्रदर्शितः, प्रदर्शितवान् इति तवतु प्रत्यये प्रदर्शितवान् इत्यपि तत्र रूपं भवति। प्रदर्शितवान् इत्यपि रूपं भवति। एवं रूपद्वयं तस्य भवति, प्रदर्शितः प्रदर्शितवान् इति। एवं तावदेव तत्र विवरणमस्ति। धर्षितं तेन इति तस्य भावार्थे धर्षितं तेन इति तदपि उक्तं, तत्र उपसर्गरहितं भवति। अग्रिमं सूत्रं मृषत् तितिक्षायाम् इति अग्रिमं सूत्रं। मृषत् तितिक्षायाम् मृषस्तितिक्षायाम् इति सूत्रमस्ति। तत्र सूत्रसंख्या मृषः तितिक्षायाम् इति द्विपदं सूत्रम्। मृषः तितिक्षायाम् इति द्विपदं सूत्रं। तत्र एवमस्ति, मृषः इति पञ्चम्यन्तं, मृषधातु मृष तितिक्षायाम् इति धातु अस्ति। मृष तितिक्षायाम् इति धातु, तस्मात् धातोः अतिदेशसूत्रम् अकित्वातिदेशः, अकित्वद्भावः विधीयते। पूर्वोक्तप्रकारेण किं विधीयते? अकित्वद्भावः विधीयते। अर्थात् क्तप्रत्ययः अस्ति, कित् अस्ति, परन्तु कित् नास्ति, कित् इव न भवेत्, अकित् इति तस्य भावः क्रियते। अकित्वद्भावः अतिदेशसूत्रमस्ति। मृषः तितिक्षायाम्, मृषेः धातोः तितिक्षायाम् अर्थे निष्ठा सेट न कित् भवति इति। अर्थात् इट् प्रत्यये परे मृषधातु क्तप्रत्ययः, इट् सहित क्तप्रत्ययः, सेट् त इट् सहित क्तप्रत्ययः परे भवति चेत् तस्य कित्वद्भावः न भवति, कित् नास्ति, अकित्वद्भावः विधीयते। अकित्वद्भावविधानेन अंडरलाइन करोतु, किं भवति? अकित् अस्ति चेत् गुणः भवति, वृद्धिः भवति, गुणवृद्धिः भवति। कित् अस्ति चेत् गुणवृद्धिनिषेधः भवति इति अस्माभिः सर्वदा आचार्यः अकित्वद्भावं करोति चेत् गुणवृद्धिः निश्चितमस्ति। तत्र गुणो वा वृद्धिर्वा तत्तु निश्चितमस्ति, तदर्थमेव अकित्वद्भावः क्रियते। तत्र अकित्वद्भावः कृतः। तर्हि किं भवति? तितिक्षा इत्यस्य क्षमा इत्यर्थः। मर्षितः मर्षितवान् इति रूपं भवति। सेन्निष्ठा किन्न स्यात् इति सिद्धान्तकौमुदी। सेन्निष्ठा किन्न स्यात्
इति सिद्धान्तकौमुद्याम् अस्ति। सेन्निष्ठात् किन्न स्यात् इति सिद्धान्तकौमुदी मध्ये तत्र विवरणमस्ति। समानमेव विवरणं, तत्र अधिकभेदः नास्ति। इट्टसहित निष्ठा प्रत्ययस्य किद्वद्भावः न भवति इति सेन्निष्ठा कित् न स्यात् इत्यर्थः। अत्र पश्य, सेन्निष्ठा कित् न स्यात् इति उक्तं। तत्र मर्षितः मर्षितवान् इति अस्ति। तत्र केवलं तस्मिन् अर्थे, तितिक्षायामेव अर्थे, यदा यत्र अविस्पष्टम् इत्यर्थेऽपि भवति। अविस्पष्टम् इत्यर्थे तु तत्र किं नास्ति, एवम् एवम् अकित्वद्भावः नास्ति। पश्यामः वयम्। मृषधातु, पश्यतु, तत्र एवमस्ति, मृषु तितिक्षायाम् इति दिवादिगणधातु, अनन्तरं मृषु सेचने सहने च इति अपरमपि एकधातु अस्ति। मृष तितिक्षायाम् इति तत्र एकमस्ति। यत्र अस्पष्टता भवति तत्र तादृश अर्थेऽपि यदस्य प्रयोगः भवति, तत्र नास्ति। पश्यतु, मृष तितिक्षायां, मृष्यति, मृष्यतः, मृष्यन्ति, मृष्यसि, मृषतः, मृष्यथा, मृष्यामि, मृष्यावः, मृष्यामः, मृष्यते, मृष्यते, मृष्यन्ते इत्यपि रूपं भवति। एवम् उभयपदी अस्ति। तत्र एवमस्ति मृष धातु। मृष धातु किम् उदाहरणमस्ति? मर्षितः इति अस्ति। मृष धातु, मृष धातोः तप्रत्ययः इट् सहितः, इट् सहितः अस्ति। तत्र इट् अपि वयं कुर्मः। इट्टागमः अपि भवति। इट्टागमः मृष धातु निष्ठा प्रत्ययः भवति, इट्टागमः भवति। इट्टागमः भवति चेत् मृष इत इति भवति। इदानीं मृष इत तितिक्षार्थे अस्ति। तेन किं भवति? अनेन सूत्रेण मृषस्तितिक्षायाम् इति सूत्रेण वस्तुतः इट् अस्ति, वस्तुतः एतत् कित् अस्ति, एतत् कित् अस्ति, परन्तु तस्य कितः किं करोति? कितः स्थाने तत्र किं कृतवन्तः? कित् अस्ति चेदपि तस्य किं करोति? अकित्वद्भावः क्रियते। तर्हि एवं भवति, अकित्वद्भावः। कित् अस्ति चेदपि अकित्वद्भावः अस्ति तस्य। तेन किं भवति? पुगन्तलघुपदस्य इति सूत्रेण गुणः। पुगन्तलघुपदस्य गुणः, लघुपदगुणः भवति चेत् किं भवति? मर्ष इति भवति। मर्ष इति भवति। कारणं तत्र मर्ष इति भवति खलु। मृ इति अस्ति, तस्य गुणः भवति चेत् मर् इति रेफसहितं भवति। मर्ष इत, अनन्तरं मर्षित इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये रुक्ते विसर्गे मर्षितः इति रूपं भवति। मर्षितः इति तत्र प्रयोगः। मर्षितः मर्षितवान्, तव तु प्रत्ययः भवति चेत् मर्षितवान् इति प्रयोगः भवति। मर्षितवान् इति भवति। तितिक्षायां किम् इति अस्ति? अपमृषितं वाक्यम् इति अस्ति। अपमृषितं वाक्यं, तत्र किमस्ति? अपमृषितम् इत्यस्य किं भवति? उपसर्गयोगेन धात्वर्थः भिन्नः भवति। मृषधातु तितिक्षार्थे अस्ति, परन्तु तत्र किं जातम्? अप इति उपसर्गः तेन सह अभवत्। अप इति उपसर्गः जातः। अप इति उपसर्गः भवति चेत् तस्य अर्थः किं जातं? तत्र अपमृष इत इति भवति। अपमृष इत,
अपमृष इत इति भवति चेत् किं जातम् इत्युक्ते इडागमः अभवत्, तत्र अकित्वद्भावः न भवति। किमर्थम्? अर्थः तितिक्षा नास्ति, तितिक्षा नास्ति। अपमृषितम् इति उपसर्गयोगेन उपसर्गबलात् धात्वर्थः भिन्नः जातः। तत्र किम् अर्थः जातः? अविस्पष्टम् इति अर्थः आगतः। अपमृषितं वाक्यम् इत्युक्ते अविस्पष्टं वाक्यम् इत्यर्थः, स्पष्टता नास्ति इत्यर्थः। तर्हि तेन किं भवति? अत्र अकित्वद्भावः न भवति। अकित्वद्भावः न भवति चेत् किं भवति? कित् अस्ति चेत् गुणः न भवति। गुणः न भवति चेत् तत्र मर्ष इति प्रयोगः न भवति। किं भवति? अपमृ पुनः षि अपमृषित इति भवति। अपमृषित तस्मात् सुप्रत्ययः, तस्मात् सुप्रत्यये अमादेशे पूर्वरूपे सुप्रत्ययः अमादेशे पूर्वरूपे अपमृषितम् इति रूपं भवति। अपमृषितम् इति रूपं भवति। अपमृषितं वाक्यम्, अस्पष्टवाक्य इत्यर्थे अपमृषितं वाक्यम् इति प्रयोगः। तर्हि एतावत् तत्र अस्ति अविस्पष्टम् इत्यर्थः। तदनन्तरं पुनः अग्रे गच्छामः। अग्रिमं सूत्रमस्ति तस्मिन्नेव प्रकरणे, तत्र प्रथमाध्यायस्य सूत्रमस्ति। सूत्रं पश्यतु। उदुबधात् भावादिकर्मणोः अन्यतरस्याम् इति सूत्रम्। उदुबधात् भावादिकर्मणोरन्यतरस्याम् इति तत्र सूत्रमस्ति। तत्र उदुबधात् भावादिकर्मणोः अन्यतरस्याम् इति त्रिपदं सूत्रम्। अतिदेशसूत्रम् अकित्वद्भावः विधीयते। अकित्वद्भावः विधीयते। अतिदेशसूत्रमस्ति। निष्ठा इति अनुवर्तते, कित् इति अनुवर्तते, न इति अनुवर्तते। अत्र किं भवति? अत्रापि एवमेवं भवति। किं भवति अत्र? अत्र एतस्य कः आशयः? उद उबधा यस्य सः उदुबधः। उकारः इत् भवति उबधायाम्। उद उत्त ह्रस्वः अकारः, ह्रस्वः उकारः, क्षम्यताम्, इत् न भवति। उत्त उबधायाम् अस्ति उदुबध धातु। उत्त उबधा यस्य सः उदुबधः, तस्मात् उदुबधात्। भावकर्मणोः इति भवन्तः जानन्ति। भावश्च आदिकर्म च तयोः इतरेतरयोगद्वन्द्वः भावादिकर्मणि। उदुबधात् भावादिकर्मणोः अन्यतरस्याम्। ह्रस्व उबधायां ह्रस्वः उकारः भवति तादृश धातु। उबधायां ह्रस्वः उकारः भवति। यदा द्युति इत्यादि, द्युति, द्युतदीप्तौ, द्युत धातु, द्युत धातोः उपधायाम् उकारः अस्ति, ह्रस्व उकारः। तर्हि तादृश धातवः उबधायां ह्रस्वः उकारः भवति। तादृश धातोः परे भावार्थे आदिकर्मार्थे च विहितः इट्ट सहित निष्ठा प्रत्ययः। इट्ट सहित निष्ठा प्रत्ययः तस्य विकल्पेन अकित्वद्भावः भवति। विकल्पेन न कित् भवति इति उक्तं। पश्यतु,
पश्यतु अत्र उदुभतात् धातोः परः भावे आदिकर्मणि च वर्तमानः निष्ठाप्रत्ययः सेट् अन्यतरस्यां न कित् भवति, अर्थात विकल्पेन अकित्वद्भावः विधीयते। वैकल्पिकः अकित्वद्भावः अर्थात कित् भवति इति एकः पक्षः भवति, कित् न भवति इति अपरः पक्षः भवति। इत्युक्ते गुणः वैकल्पिकः भवति। तत्र द्युति इत्यपि द्युतितः इत्यपि रूपं भवति, द्योतितः इत्यपि रूपं भवति। किद्वद्भावः कित् अस्ति चेत् द्युति भवति, अकित्वद्भावः भवति चेत् द्योत भवति, गुणः भवति इति एतस्य भेदः। एतावदेव अद्य वदामि। एतस्य पुनः अग्रिमं तत्र एतस्य विवरणमहं श्वः करिष्यामि। अद्य इदानीं वयम् अत्र तिष्ठामः। अद्यतनवैशिष्ट्यं नाम अस्माकं वर्गस्य अद्य 75तमः वर्गः एषः। इत्युक्ते इदानीं 25 वर्गाः अपि भवन्ति चेत् अस्माकं 100 वर्गाणां पूर्णता भवति एतस्य कक्षाः। 75th क्लास् अद्य समाप्तम्। सर्वेभ्यः शिवरात्रि शुभकामनाः। धन्यवादः महोदय। अस्तु, भवतेऽपि शान्तिमन्त्रेण समाप्य। सर्वे भवन्तु सुखिनः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। धन्यवादः।